ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಇಂದು ವೃದ್ಧಿಯೋಗದ ಆಷಾಢ ಅಮಾವಾಸ್ಯೆ. ಈ ದಿನ ನಾವು ಶ್ರೀಕೃಷ್ಣಯಾಮಲ ತಂತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ರಣಹರ್ತ್ರ ಗಣೇಶ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವು ಶ್ರೀ ಉಮಾಮಹೇಶ್ವರ ದೇವರ ಸಂವಾದದ ರೀತಿಯಲ್ಲಿದೆ ಮತ್ತು ಈ ಮಂತ್ರದ ಸಾಲುಗಳನ್ನು ಶಿವದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಎಲ್ಲ ರೀತಿಯ ಋಣಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ಸಾಲಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಹಣದ ಹೊಳೆಯೇ ಮನೆಯಲ್ಲಿ ಹರಿಯುತ್ತದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರವು ಪಿತೃದೋಷವನ್ನು ಹಾಗೂ ಸಂಕಷ್ಟಗಳನ್ನು ಪರಿಹಾರ ಮಾಡುತ್ತದೆ. ಇಂದು ಈ ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಗಣೇಶ ದೇವರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ರಕ್ತಭೇದಿಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 1 ಕಪ್ ಗಟ್ಟಿ ಮೊಸರನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ. ಈ ಮೊಸರಿಗೆ 5 ಕಾಳು ಮೆಂತೆಯನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ರಕ್ತಭೇದಿ ನಿಯಂತ್ರಣಕ್ಕೆ ಬರುತ್ತದೆ. ಇದನ್ನು ಸೇವಿಸಿದ ನಂತರವೂ ರಕ್ತಭೇದಿ ನಿಲ್ಲದಿದ್ದರೆ ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಗಣೇಶ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ ಗಣೇಶರಣಂ ಛಿಂದಿವರೇಣ್ಯಂ ಹುಂ ನಮಃ ಫಾಟ್. ಇಮಂ ಮಂತ್ರಂ ಪಠೇದಂತೆ ತತಶ್ಚಾಶುಚಿ ಭಾವನಃ. ಓಂ
गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ
गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट्
इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट्
इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट्
इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशरणं छिन्दिवरेण्यं हुं नमः फाट्
इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्चाशुचिभावनः